Realmente स्वामी पद पुरुषः प्रणामम्। बरोबर बरोबर. यंत्र रचनाभिर्मंत्र विशेषान् बहुप्रकारयुतान् इत्यो जी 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 स्वामी। पठ्यताम् कथयिष्ये मंत्रविदाम् ऐहिकपारत्रिकाप्तये सुधियाम्. अस्मिन् यंत्र प्रकारा एव सन्ति. यह संवरण सूक्त संजानाना सूक्तम संज्ञान सूक्तम और समान सूक्तम इति बहुविधाः पर्यायाः सन्ति. एकस्यैव अस्य प्रयोगाः तदनन्तरं वारुणमन्त्रस्य फलं वरुणमन्त्रं भवति. तत्र किं भवति ऋणापाकरणाय ऋणानाम् अपाकृत्यर्थं वरुणमन्त्रस्य उपासना क्रियते. ऋगेयं ऋणमोचिनी स्यात् जपैर्हुतैः तर्वणैश्च मन्त्रविदः सम्प्राप्तदुर्गतैरपि सद्यो हृद्याञ्च संवहेत् लक्ष्मीम्. ऋणमोचिनी जप होम तर्पण इत्यादिभिः मन्त्रवेत्तुः दुर्गतिं प्राप्तः. दुर्गतिर्भवति यस्य ये कुर्की दिवालिया इति जायते ऋणानाम् अनपाकरणेन यत् राजबाधा लोकबाधा भवति तत्र प्रसक्तस्य अपि अस्य वरुणमन्त्रस्य जपेन तस्य बाधा अवगच्छति और आन्निर्ण्यम् अपि तस्य भवति. इदानीं यन्त्ररविरचना मन्त्रविशेषान् इति पठ्यताम्. इतः अग्रे मूलं पठ्यताम्. त्रिगुणितसंज्ञे मायालङ्कृतकोणितया अभिसंविते च या विशेषकृत तत्तां तामपि सङ्ग्रहणे संविदधे कोणलतिमतुदात्तरकल कलद मृतपुरितवर्ण्ये परिपातबिन्दोर्मध्यकटबीजस्थितां सुधा धारया परिस्फुटया पूर्णसुपुम्नारन्ध्रां साध्यतनं संस्मरन् शिरसि वद्यात्तेनारोगी पुरुषप्रज्ञावान् दीर्घमायुराप्नोति कुमण्डलकोर्मचतुर्थात् पिता शिरोरुजाद्रार्तिराम अत्र मन्त्रस्य विशिष्टमन्त्रेभ्यः द्विगुणितं षड्गुणितं द्वादशगुणितं घटार्गलम् एवं त्रिप्रकाराणि यन्त्राणि यत्र प्रतिपाद्यन्ते. एभ्यः लौकिक पारलौकिक उभयविधा अपि प्राप्तिर्भवति. सम्पदः प्राप्तिर्भवति. त्रिगुणयन्त्रं किं मध्ये मायाबीजम् ईङ्कारम् अलङ्कृत्य त्रिकोणेषु त्रिस्रिषु अपि कोणेषु यत् मायाबीजेन एव उभयतः तस्य एनं परिवृत्य तदनन्तरं यद्वा मध्ये हृल्लेखां विलिख्य और हकार रकार और ईमकार इत्यस्य मध्ये साध्य नाम विलिखेत. तदनन्तरं चतुर्थस्वरः ईमकारं विलिखेत. तदनन्तरम् अस्य परितः उभयतः बम बीजं बम ईं बम एवं लिखेत. तदनन्तरम् अमृतबीजेन प्रवहति अमृतस्य धाराया त्रिकोणम् इत्यस्य मध्ये हृल्लेखायाः बिन्दुम् एवं भाव्यते यत्रिणो तस्य मध्यधारायाः हृल्लेखायाः उपरि बिन्दुः नादः तत् सर्वं आप्लाव्यते एवं तत्र चित्रे लिखेत. पुनः हृल्लेखया बिन्दुः इत्यस्मात् प्रवहतीममृतधारया साध्यस्य सुषुम्नापथम् आप्लावितं. सुषुम्ना नाड़ी इत्यादि नाड़ी पथम सुषुम्ना नाड्यां सुषुम्ना रंध्रे तत् अमृतं प्रविशति और संपूर्णं नाड़ीजालम् आप्लावयति एवं भाव्यते. अनेन यंत्रेण साध्यस्य यंत्रं विलिख्य साध्य मूर्धनि संस्थाप्य यद्वा तत्र केशेषु निबध्य यदि स्थापयेत् चेत् तेन पीडितः व्यक्तिः स्वयं यद्वा पीडितः यः ज्वरार्तः एक प्रकारे एक परार्थं यदि क्रियते तर्हि यस्य शिरसि तं यन्त्रं विलिख्य धार्यते
तत्र यन्त्रलेखकेन आचार्येण एवं भाव्यते यत्र यन्त्रात् यन्त्रस्य लेखाया उपरि बिन्दुस्थानात् अमृतधारया बिन्दुः तत्र रेलेखायाः मात्राणाम् अविशेचनं भवति ततः निर्गत्य सैव तदैव अमृतं साध्यस्य ज्वरार्थस्य रुग्णस्य वा सुषुम्नानाड्यां प्रविशति इति भाव्यते। द्वितीयपक्षे रोगिणा स्वयम् एवं भाव्यते। रोगिणा एवं भाव्यते यद् मम मूर्ध्नि स्थितात् यन्त्रात् अमृतस्य धारा स्रवति सा धारा मम सुषुम्ना पथे सुषुम्ना नाड्यां प्रविशति एवं भावयतुः किं भवति अनेन साध्यस्य शिरोरोगः दूरं गच्छति। शिरोरोगः भवति चेत् माइग्रेन इत्यादिकं तस्य अपगच्छति, स पुरुषः प्रज्ञावान् जायते और तस्य आयुः वर्धते। ये भवति त्रिगुणयन्त्रस्य विधानम्। अस्यैव नाम शिरोहरयन्त्रं शिरोरोगहरयन्त्रम् अपि भवति। त्रिगुणयन्त्रस्य उपरि उकारस्य उपरि कोणे तुरीयं बीजं विलिख्य तत्र तुरीयम् अकार उकार मकार मकार उकारस्य उपरि तुरीयबीजं विलिख्य ईंकारं विलिखेत तदनन्तरं कूर्मसंज्ञकवर्णं कूर्मझकारः भवति कूर्मवर्णं तं विलिख्य यन्त्रेण चन्दनकर्पूर इत्यादिभिः तं यन्त्रम् उपलिप्य शिरसि निबध्य शिरसा शिरोरोगः नश्यन्ति तापजनितज्वरादिरोगाणामपि प्रशमनं भवति। अग्रे लिखितं लिख्य पठ्यतां तद्यन्त्रयुगं विलिखेत विलसितसाध्यसाधकाख्ययुक्तम् साध्यमदत्तात् कृत्वा बद्ध्वा अत्र तपितो साधको नित्यं विरिनाहनेन तु सद्यः साध्योऽस्य वशेद् भवेद् यत्नेन तत्तु खनित्वागारे पुत्रान्नं सिद्धमधुवत्करं खाद्यार्थं शक्तिवन्नो नरहरिमपि नृप्रये च प्रीपत्तौ कर्मालिख्य अथलोक्ते तन्दगमपि संस्थाप्य जपत्वा तशक्त्या आगारे स्थापयित्वा नरमुदकनिधे मुदकनिधे चित्रपत्रे लिखित्वा दीपाग्नौ स्थापयित्वा त्रिमवलधिया सम्यकालीनं कर्षयेयुः। प्रथमे अत्र सप्तमे षष्ठे सप्तमे च श्लोके वशीकरणप्रयोगः आसीत्। तत्र मध्ये साध्यनाम और यस्य वशीकारः क्रियते तं नाम लिखित्वा पुस्तके तत्र शय्यादौ स्थापयेत् तेन वशीकरणं भवति। और यद्वा तृतीये यन्त्रं गृहे निखन्य तस्य उपरि चुल्लिकायां यत्किमपि पच्यते तस्य भोजनेन तस्यां चुल्लिकायां निर्मितस्य भोजनेन सर्वेपि जनाः वशलाः भवन्ति। वशीकरणं भवति सर्वेषां। तदनन्तरम् आकर्षणयन्त्रम् नूतनमृत्तिकापात्रे त्रिगुणितं यन्त्रं निर्माय तस्य मध्ये रिल्लेखां विलिख्य और तस्य रकार हकार रकार ईंकार मध्यवर्ती ईंकारस्य रिल्लेखायाः मध्यवर्ती यः रन्ध्र तत्र पुरुष साध्यपुरुषस्य यस्य आकर्षणं क्रियते पुरुषः वा देवदत्तस्य रमायाः वा एवं आकर्षणं यस्य क्रियते देवदत्तस्य यः साधयति साधकस्य और यस्याः आकर्षणं क्रियते तस्याः षष्ट्यन्तं नाम लिखित्वा लाम लिखित्वा त्रिकोणस्य बहिः रिल्लेखां विलिख्य तदनन्तरम् आकर्षय पदं विलिखेत। तदनन्तरं चतुर्थस्वरम् ईंकारम् उभयतः नृसिंहबीजं क्षरौम् इति एकस्मिन् पार्श्वे ईंकारः तस्य उभयोः पार्श्वयोः क्षरौम् बीजं विलिखेत। अनेन विधिना निर्मितेन यन्त्रेण प्राणप्रतिष्ठां विधाय प्रतिदिनं सहस्राधिकम् अर्थात् अष्टोत्तरशतहृल्लेखायाः जपेन तं यन्त्रम् अभिमन्त्रयेत। स्वगृहे एनं यन्त्रं संस्थाप्य पुरुषः वा स्त्री वा स साधकस्य वशगाः भवति। और अस्य एनं यन्त्रं यदि ऐरण्डपत्रे ऐरण्ड भवति ऐरण्ड भवति अरण्डी नहीं ऐरण्ड इति भवति
ऐरण्ड इति कश्चित् ये वृक्षविशेषः भवति, तस्य पत्रे विलिख्य ऐरण्ड वृक्षस्य पत्रे विलिख्य दीपके तस्य दीपज्वालायां प्रताप्य यदि गृहे स्थाप्यते तदानीम् और यत्र जलादिसङ्ग्रहः भवति कण्डनी पेट् यत्र किं भवति ये जलसङ्ग्रहः भवति कुम्भारीणां यत्र सङ्ग्रहः भवति जलस्य कुम्भेषु तत्र संस्थाप्य जनानाम् आकर्षणं भवति। एतावता त्रिगुणितयन्त्रस्य विधानम् आसीत्। इदानीं षड्गुणयन्त्रं पठ्यताम्। त्रिगुणविहित विधय षड्गुणिते च प्रयोजनीयास्यु रक्षाकरणे विहितं तत्प्रायः प्रचुरमन्त्रयुक्तया आकाक्ताक्तवीत्पट्टि दहनप्ति साध्या वयम् अक्षि श्रीस्मरसन्तपम् कुयुगरन्मद्दचिन्तावनि इत्थं षड्गुणितं विलिख्य जपितं मन्त्रे ददाको ग्रामे पुरे वा चिरं पारत्ला एवं परस्पर पुटितं भूपुर भवति चतुष्कोणस्य मध्ये षड्कोणं चतुष्कोणं विलिख्य तस्य मध्ये षड्कोणं विलिख्य षड्कोणस्य मध्ये षट्सु एकैकस्मिन् कोणे हृल्लेखां लिखेत्। अर्थात् षड्वारं हृल्लेखां विलिखेत्। तस्य मध्ये आं श्रीं क्लीं क्लीं ह्रीं श्रीं क्रों अर्थात् आं ह्रीं क्रों अर्थात् रमाबीजं मायाबीजं मादनबीजं आदौ श्रीं ह्रीं क्लीं तदनन्तरं क्लीं ह्रीं श्रीं और उभयतः आं ह्रीं क्रों इत्यनेन आं क्रों एभ्यः संपुटितं कृत्वा भुवनेश्वरी बीजेन रकारस्य पार्श्वे भुवनेश्वरी बीजस्य हृल्लेखायाः हकार रकार इत्यस्य अग्रे साध्यनामाक्षरं लिखेत्। एनं यन्त्रं यदि शक्तिप्रणवेन अत्र शक्तिप्रणवः हीं हकार यकार ईंकार एव लिखितं तो तेन श्रीकां बीजाभ्यां वेष्टितं कृत्वा उभयतः भूपुरस्य अष्टकोणेषु चिन्तामणिबीजं क्षरौं अर्थात् नृसिंहबीजं विलिखेत्। एवं षड्गुणितं यन्त्रं निर्माय शक्तिमन्त्रेण हृल्लेखया तं बारं अभिमन्त्र्य पुरा यद्वा बारं बारम् इत्युक्ते पुरा यदा प्रोक्तम् एकसहस्राधिकं हृल्लेखा जपेन अभिमन्त्र्य तं मन्त्रं नगरे तस्य धारणेन युद्धभूमौ समरे वा नगरे वा राजसभायां वा यद्वा योषिदादीनां मध्ये वा तं लिखित्वा ससाधकः सर्वेषां प्रियतां व्रजेत्। सर्वेभ्यः स अतीव कमनीयदर्शनः मनोहरः जायते। षड्गुणिते प्रयोगो अन्यः। षड्गुणयन्त्रस्य परप्रयोगः चिन्ता रत्नाश्रिता स्त्री त्रियुगमतनसिंहावृतान्तस्तवीजम् अग्रे पृच्छतु। तादृं प्रादो साध्यविधानं बहिरपिलिविवे प्राणलोमा विवीतं क्षमाबिम्बद्वन्द्वव्रन्ध्रपरे प्ररचितचतुर्णं ग्रहोन्मादभूता व्याधिक्नं यन्त्रमस्मिन् कृतकलशवेधिर्गर्भरक्षाधिकारी द्वादशगुणिते त्रिलक्ष्मीनृसिंहाबीजं महेन्द्रापुरवितं चितालिप्तं पुरलघुधूपितमन्तः प्रबन्धकर्मयुतम्। अत्र षड्गुणितयन्त्रस्य कर्णिकायां हृल्लेखां विलिख्य षट्सु कोणेषु रकार ककार शकार मकार रकार यकार औकार और उ इत्यनेन निर्मितं एतान् विलिखेत षट्कोणेषु और मध्ये चिन्तामणि बीजं क्षम षकार मकार यकार रकार ओंकार इति लिखित्वा षट्कोणेषु ह्रीं हृल्लेखा और नृसिंह बीजेन षट्कोणं वेष्टयेत्। षट्कोणस्य वेष्टनं कृत्वा तदनन्तरम् अनुलोम विलोमक्रमेण मात्रकाभिः परिवेष्ट्य एनं यन्त्रं यदि चतुरस्र निर्मिते भूपुरस्य अष्टकोणेषु प्रणवः भुवनेश्वरी बीजम् अर्थात् हृल्लेखा अजपा नाम हंसः तो ओम ह्रीं हंसः विलिख्य षड्गुणितं यन्त्रम् अनेन यन्त्रेण ग्रह
उन्माद भूत व्याधि इत्यादीनां नाशः भवति। अस्य यन्त्रस्य उपरि यदि घटं संस्थाप्य भुवनेश्वरी अम्बिकायाः पूजनं क्रियेत चेत् तदनन्तरं साधक गर्भरक्षाकर्मस्य प्रयोगे अधिकारी भवति। गर्भरक्षा गर्भे यदानीं गर्भ सुखं सूयेत गर्भिणी गर्भरक्षा इत्यादीनां प्रयोगः अनेन षड्गुणितयन्त्रेण कर्तुं शक्यते। इदानीं द्वादशगुणितयन्त्रः। द्वादशगुणितयन्त्रे द्वादशगुणिते स्त्रिलसद्नृसिंहाबीजं महेन्द्रपुरवीतम् हितालिपन्पुरलघुपतिमन्तापवद्यकर्मयुतं यपुत्रेषु दिक्सु निकन्यात्तीमायां द्वारतोरानाथो वपदेशा विगुप्तरेता गुप्ततमा सूरिवीत्रा प्रोक्ता अलदलनिशाकुचीतैर्मत्रिणे पट्टे विलिख्ययन्त्रमिदं ते रत्थापनकर्मप्रदयप्तं प्राङ्गणे स्नेन्मन्त्रे तत्र विशन्ति न चौरा ग्रहकृत्या सान्निकेता रक्षा च वारणम् अभिवृद्धे सम्पदां भवेत् चिरात् अचिरा। अत्र अस्य द्वादशगुणितयन्त्रस्य मुख्यं फलं भवति यस्य गृहेषु उत्पातः भवति, वास्तुदोषः भवति, भूतपिशाचादि उत्पन्नदोषाः भवन्ति। गृहे पत्र इत्यादिकं यत् गृहे हानिर्भवति, वह्नि तत्र वह्नि इत्यादिभ्यः यदुपद्रवः भवति वास्तु व्याकोपेन, तो एनं मंत्रं गृहे प्रांगणे निखन्य स्थापनेन तस्मिन् गृहे चौराणां प्रवेशः न भवति। चौराः यदि कथञ्चित् प्रविष्टाः अपि ते तत्र तेषां स्तम्भनं भवति। प्रपञ्चधारस्य एकादशपटले यत् विगत तत्र मन्त्रादिरहितद्वादशगुणितयन्त्रं निर्माय, यथा पुरा द्वादशगुणितं यन्त्रम् आसीत् एकादशमे पटले, तादृशं यन्त्रं निर्माय तत्र द्वादशसन्धिस्थलेषु त्रिशूलं लिखित्वा तस्य अग्रभागे क्षरौं मध्ये ह्रीं और लिखित्वा त्रिशूलस्य अग्रभागे और तस्य मध्ये साध्य साधक कर्म, ये साध्य साधक कर्म यदा रक्षां कुरु, साधक साध्य विधानम साधक विधानम और कर्म अमुकस्य रक्षां कुरु एवं कर्म लिखित्वा तदनन्तरं यन्त्रस्य बहिः परितः कोणानां बहिः चतुष्कोणानां लेखनं कुर्यात्। तदनन्तरम् एवं पञ्चयन्त्राणि निर्माय, एक उपरि पार्श्वयोः, अधः पार्श्वयोः और मध्ये पञ्चयन्त्रान् निर्माय तेन शीतरसेन संलिप्य, शीतरस लिसोढ़ा इति नामधेयः कश्चित् ये भवति वृक्षः, कश्चित् फलं भवति। देशभाषायां लिसोढ़ा भवति, संस्कृतभाषायां शीतं भवति। तस्य रसेन तम् उपलिप्य गुग्गुलु अगरु इत्यादीनां धूपेन धूपं तत्र समर्प्य तेन यत्रापि ईदृशं यन्त्रं भवति, गृहस्य पुरस्य देशस्य सर्वत्र अस्य रक्षणं भवति। कोऽपि शत्रवः तस्मै बाधां कर्तुं न शक्नुवन्ति। अलदलनिशाकुशीतैः स्वर्ण रजत ताम्र इत्यादिभिः निर्मिते पट्टे यदि हरिताल तमालपत्रं भवति, पान् इत्यस्य रसेन, हरिद्राचन्दनेन, कर्पूर अगुरु इत्यादीनां मिश्रणेन निर्मित रसेन द्वादशगुणितं यन्त्रं निर्माय, ये द्वादशगुणितयन्त्रम् एकादशमे पटले अस्माभिः अधीतं, तत्र ये एवं निर्माय तस्य परितः उपरितः वा कोष्टकानि निर्मीयन्ते, 12 कोष्टकानि निर्मीयन्ते। तादृशं यन्त्रं निर्माय और 1,000 भुवनेश्वरी मन्त्रेण अस्य जपं विधाय तदनन्तरं यदि गृहे प्राङ्गणे वा निखन्यते तत्र चौराणां प्रवेशः न भवति, वास्तुदेवताजन्य बाधा भूतप्रेतादि बाधा नश्यति और वह्नि आग्निदाह और पत्रादि निपतनं तत्सर्वं तत्र सर्वेभ्यः रक्षा भवति
और संपत्तिः अपि तस्मिन् स्थले बहु फलति, बहु वृद्धिं अभिवर्धते। द्वादशयन्त्रानन्तरम् इदानीं घटार्गलयन्त्रस्य विधानं वर्तते। घटार्गलयन्त्रं पठ्यताम्। तद्वद् घटार्गलाख्यं यन्त्रं नीले विलिख्य पट्टवरे मोचकखाद्य प्रतिकृते हृदये गुलिकां विधाय निक्षिप्य त्रिमधुरयुक्ते पात्रे विन्यथा अभ्यर्च्य गन्धपुष्पाद्यै बलिमपि विकीरेद्रात्रिषु सप्ताहादानयेत् वधूमिष्टान्तामेवाप्युतिकृतिमग्नौ किञ्चित् प्रतापयेज्जपन् शक्तिं पाशाङ्कुशमनुसाद्य द्यावविधिर्भित् आहीतति इति नामनु त्रिरप्ताद् गर्वित धियमपि सुरंगाना मंत्री आकर्षे निजवांटा प्रदायिनी मदनमान अभिफलित घटार्गलयन्त्रम् अस्य एकादशमे पटले घटार्गलयन्त्रस्य निर्माणविधिः आसीत्। घटार्गलमन्त्रे एकादशमपटले घटार्गलमन्त्रं तत्र घटसदृशं यन्त्रं निर्मीयते, तस्य नाम घटार्गलमन्त्रम्। घटार्गलमन्त्रं नीलकोशे कौशेयवस्त्रोपरि कौशेय भवति, पट्टवस्त्रम् अर्थात् किं भवति, किं नाम नीलकौशेय पट्टवस्त्रं, नीलपट्टवस्त्रोपरि घटार्गलयन्त्रं विलिख्य मोचकसाध्यप्रकृतिहृदये गुलिकां निक्षिप्य तत्र साध्य तत्र मोचक अर्थात् अनेन मधुच्छिष्टेन साध्यस्य प्रतिमां निर्माय तस्य हृदये संस्थाप्य तां प्रतिमां त्रिमधुरपात्रे विनिक्षिप्य, त्रिमधुरसंभृते पात्रे विनिक्षिप्य पुष्पगन्धादिभिः तस्य पूजनं कृत्वा रात्रौ तस्मै बलिं दद्यात्। तो अनेन पूजनेन सह ये योषिताकर्षण प्रयोगे अस्य विनियोगः भवति। तो यत्र क्वापि स्थिता सा महिला साधकं प्रति आगच्छति। यद्यप्यन्तरपुरं गता इति यथा ललितासहस्रनामसु वर्तते, तो एवमेव घटार्गलयन्त्रस्य उक्तविधानेन पूजनं विधाय योषितादीनाम् आकर्षणं भवति इति। अस्य विस्तरः अन्येपि प्रयोगाः घटार्गलयन्त्रस्य श्वः अध्येष्यामः। अत्र वाग्भवबीजस्य अनुष्ठानप्रकारः वर्ण्यते स्म। तत्र स्वतन्त्रोपास्तौ एकैकस्य बीजाक्षरस्य एकैकस्य बीजस्य अपि भवति, द्विप्रकाराणामपि भवति, द्विक्रि मिलित्वा अपि भवति। और तत्तत् कामना भेदेन एकैकं यदि वा पृथक् क्रमगतं यद्वा स्थितं व्युत्क्रमात् अत्र लिखित तत्र प्रकाराः सन्ति। एकैकं यदि वा पृथक् क्रमगतं यद्वा स्थितं व्युत्क्रमात् यं यं कामोपेक्ष्येन विधिना सन्तर्प्यते। एकैकं यदि वा पृथक् क्रमगतम् एकैकं वा आदौ वाग्भवबीजं, तदनन्तरं क्लीं बीजं, तदनन्तरं सौः पाडवबीजं। यदि वा पृथक् क्रमगतम् आदौ कामबीजं, तदनन्तरं शक्तित्रिशूलबीजं, तदनन्तरं वाग्भवबीजं पृथक्। यदि वा स्तं व्युत्क्रमात्, यदि व्युत्क्रमे आदौ बाडवबीजं, तदनन्तरं कामबीजं, तदनन्तरं वाग्भवबीजं। एवं यस्य यादृशी कामना स्यात् तत्तत् कामनाभेदेन बीजाक्षराणां विनियोगः अपेक्षते। किन्तु तत्सर्वं भवति गुरोः आज्ञया, गुरुणा अनुज्ञाप्य एवं भवति, स्वातन्त्र्येण नहि।
अनाहत शीर्ष्णी वाग्युषाणा सोमस्य तृप्यतु पूर्णाहम विमर्श रूपाम अनाहत लक्षणाम वाचम। वाक् नाम अनाहत लक्षण, आनंदमल लक्षण अनाहत नाम्नि देशे नादात्मना परिणतम तबरूपमीशे प्रत्यंग मुखेन मनसा परिचीयमाना शंसन्ति नेत्र सललैः पुलगैष्टदन्। वाग्भवस्य शब्दसृष्टिपरत्वात् अत्र अनाहत नाद एव भगवत्याः पारमार्थिकं रूपं मन्यते। सुस्फीत स्फटिक घटिताक्षसूत्र नक्षत्र निचय चक्र परिवर्तन विनोद संदर्शित निशास्मय चारे सुचारे महाज्ञानमय पुस्तकं हस्तपदमेत्र वामे दधत्या भवत्या स्फुटं वाम मार्गस्य सर्वोत्तमत्वं समुपदिश्यते। वाम मार्गस्य सर्वोत्तमत्वम् अत्र वाम नाम शोभनम् अतीव कमनीयं मनोहरं तद्भवति वाम। वाम मार्गस्य सर्वोत्तमत्वं समुपदिश्यते। महाज्ञानमयं पुस्तकं हस्ते धृत्वा, वो महाज्ञानमयं हस्तपद्मे यद् महाज्ञानमयं पुस्तकं वर्तते तस्य तेन किं सूच्यते यत् वाममार्गस्य एव सर्वोत्कृष्टत्वं। तत्र अयं भावः वाम के केषाञ्चित् वमन इति सृष्टिक्रिया प्रामुख्येन अपि वमः वमनक्रियापरत्वात् वाम सृष्टिक्रिया वमनं तत्र भवति। भरणरमण वमन इति भैरवस्य कृत्यतृतीयेषु वमनकृत्यं भवति। सशिक्षोन्मेषस्य सशिक्ष्य सृष्टिक्रमस्य एव सर्वोत्तमत्वम् इति कृत्वा इति ज्ञापयितुं भगवत्याः हस्ते प्रमाणभूतं पुस्तकं विद्यते धार्यते। रक्तकलेवरां सकलां सितेतरासन वसन सुमनोनुलेपना भरणाभिरामां सुसितादिदेवी दत्त अलक्षवेशो दत्तौ अलक्षवेशो जितेन्द्रियः साधको न्यासेन आत्मसात् कृत्वा सधूपदीपनैवेद्यादिभिः धवलैश्च मस्तके हृदि स सम्पूज्य मस्तके हृदये देवीं श्वेतवर्णां सर्वशुक्ला सरस्वती। अत्र सरस्वती रूपेण वाग्भवकूटस्य अधिष्ठात्र्याः दीप्याः अर्चनेऽपि पुष्पाक्षत धूपदीपनैवेद्यादीनि अपि श्वेतवर्णानि भवन्ति। मस्तके हृदि सम्पूज्य देवात्मान्तरम् अपि अन्तर्यागेन वक्ष्यमाणेन परां निष्कलां कुण्डलिनीं तेजोरूपां वागीश्वरीम् अभ्यसेद इति उपक्रमाभिप्रायः। बीजरूपामित्यारभ्य चिन्तयेदित्यन्तस्यामर्थः एवं सकलां वागीश्वरीं सम्पूज्य मृणालतन्तुवत् सूक्ष्मरूपिणी तत्र देव्याः स्थूलं रूपं यत् प्रोक्तं तत्तु भवत्येव वीणा। यह पुस्तक अक्षमाला वीणा और माला इत्यादि अक्षमाला वीणा पुस्तक और पुस्तकादिभिः पुस्तकादीनि धारयति भगवती सरस्वती भवति। धारयतीं स्थूलरूपिणीं ध्यायेत। तदनन्तरं भवति सूक्ष्मरूपं। सूक्ष्मरूपम् अतीव मृणालतन्तुनिभा सूक्ष्मरूपा भवति। सूक्ष्मरूपा मृणालतन्तुनिभाया भगवत्याः अतीव सूक्ष्मकलेवरं तस्य दिव्यजा श्वेतवर्णा बालारूपा पुस्तकाक्षमालाधारिणी इति यावत्तु स्थूलम् और मस्तके देव्याम् आत्मान्तर अपि अन्तर्यागेन वक्ष्यमाणे अन्तर्यागे वक्ष्यमाणः किम् अग्रे अन्तर्यागः यथा वक्ष्यति तादृशीं निष्कलां कुण्डलिनीं तेजोरूपां वागीश्वरीम् अभ्यसेत् इति उपक्रमाभिप्रायः। बीजरूपामारभ्य सूक्ष्मरूपिणीं स्वाभासाक्रान्तजगत्त्रयां स्वप्रभया त्रिजगतीं आप्लावयन्ती निमज्जयन्तीं भगवतीं शरच्चन्द्रसमुच्चयसङ्काशाम्। एक शरच्चन्द्रमायाः ये शरच्चन्द्रमा इदानीं पर्वतेषु शरच्चन्द्रमा शरत्पूर्णिमायाः चन्द्रमा यत् उज्ज्वलं भवति तस्य आलोके ग्रन्थाः पठितुं शक्यन्ते। शरच्चन्द्रसमुच्चयसङ्काशा तादृशानाम् अनेकानां चन्द्राणां समुच्चय सदृशी भासमाना भगवती अतुलप्रभाम् अग्निवर्णाम् आग्नेय अग्निवर्णां वाग्भवबीजरूपां मूल तत्र अग्निवर्णा तेजस्वी और
शीतला, अग्निकोटि सुशीतला, अग्निकोटि प्रवाह रूपाम और चंद्रकोटि सुशीतलाम एवं वाग्भव बीज रूपाम मूल वलय कमल कर्णिका निषण्णाम मूलाधार चक्रे चक्रस्य कर्णिकायाम निषण्णाम श्रृंगाटक पीठोदर श्रृंगाटकम भवति ये त्रिकोणम त्रिकोणस्य मध्ये निश्चय बीज बिंदु स्फोटनोद्भवाम ऋजीभूताम मध्यमार्गेण चक्रपंचक निर्भेदेन तत्र हठयोपदीविकायाम् अस्माभिः प्रोक्तम् एक कपवात पित्तादि दोषेण कुंडलिनी स्वमुखेन सुषुम्ना ब्रह्मरंध्र द्वारेण स्वमुखेन पिदधति तत्र वर्तते। तो कुंभकादिभिः भस्त्रिका इत्यादिभिः तन्मलम् अपगच्छति स कुंडलिनी तस्य सुषुम्ना ब्रह्मनाड्याः द्वारं प्रविशति। अत्र कुंडलिनी श्वेतवर्णा विसतन्तु तनीयसी कुंडलिनी एव वाग्भव बीजस्य अधिष्ठात्री देवी भवति। क्वचित् त्रिश्रेणां त्रिताय ऐंकार ह्रींकार श्रींकार इति कुंडलिनी बीजं मन्यते। क्वचित् तु ऐंकार एव कुंडलिनी बीजं मन्यते। देवी भागवत रीत्या तु हृल्लेखा एव कुंडलिनी वाक्शक्तिः वाग्देवता मूलाधारस्य श्रृंगाटकस्य कर्णिकायां हृल्लेखात्मिका भगवती वर्तते। तो स्वगुरोः क्रमम् अनुसृत्य एव भगवत्याः रूपम् आदौ विनिश्चित्य तदनन्तरं तस्य जागरणादिकं कुर्यात्। ब्रह्मरन्ध्रं प्रविश्य अकुलसहस्रार कमलकर्णिका निषण्ण चिन्मय कलाषोडश हरितपूर्णेन्दुबिम्बं बिंदम बिंबमध्यन्यस्त श्रृंगाटकपीठोदरगत परमगोलक ब्रह्मरन्ध्रग्रन्थिं विनिर्भित्य ततः क्षीरधारोपमा अत्र क्षीरधारोपम सुसित सप्तषष्टिवर्णः अत्र अस्मिन् क्रमे अर्थात ये किं नामधेयः विद्यानंदनाथस्य क्रमे अर्धरत्नावली कारक क्रमे ये अवरोह क्रमे या शरीरः तत्र भगवत्यामृतस्य स्रावः श्वेतवर्णं भवति। किन्तु अस्य कारे अस्मिन् विमर्शात्मकत्वात् भगवत्याः स्रावः अमृतस्रावः भवति रक्तवर्णः। सुधाधारासारैः चरणयुगलान्तरे विगलितैः प्रपञ्चं सिञ्चन्तीं पुनर्विरसाम्नाय महसा अवाप्य स्वां भूमिं भुजगनिमध्यष्टितवनयां समात्मानं कृत्वा सुभिषि कुलकुण्डे कुहिरिणी। सा कुहिरिणी प्रपञ्चं सिञ्चन्तीं प्रपञ्चस्य शेकः यया धारया क्रियते तस्याः आसारः सुधायाः आसारः तेन क्रियते तसुधा आसारः रक्तवर्णं भवति। किन्तु अस्मिन् एतेषां क्रमे अमृतस्य धारा श्वेतवर्णा भवति। लंबिका रंध्रपदेन लंबिका भवति इंद्रघराटी तस्य रंध्रपदेन तालुमूलम् आविशति ततः जिह्वाग्रे आगच्छति। तो जिह्वाग्रात् बहिः टीपिष्काकारा जिह्वाग्रे शक्तिं ध्याय एवं ध्यायन् प्रथमबीजम् अभ्यसेत। सन्निधिं जिह्वाग्रे सन्निधिं क्रियात् इति वचनात् जिह्वाग्रे दीपिष्काकारा भगवत्या रूपं ध्यायते प्रतिपदं च विविच्य दर्शयामः। जिह्वाग्रे ध्यायते इति सम्बन्धः परां वागीश्वरीम् इति सम्बध्यते। बीजरूपां वाग्भव ज्योतिमूर्तिम् उल्लसन्तीम् उद्दीपनानन्तरं चक्रवृन्द निर्भेदनाय ऊर्ध्वस्फुरन्ति। ततः प्रकृतशृङ्गाटकपीठात् शृङ्गाटं मूलाधारे मूलत्रिकोणे अनङ्गपदावधि अनङ्ग वपुरनवयवो वा तस्मात् निष्कलो अनङ्गः प्रकाशकः परमशिवः। अनङ्गः परमशिव अनङ्गः नाम निरवयवत्वात् अनङ्गः परशिव। अत्र रूढी यद्यप्यनङ्गः तु कामदेवी रूढिर्भवति किन्तु अनङ्गवपुः अर्थात् निरवयवः निष्कलः स्वप्रकाशात्मा परमेश्वरः। तदेवाकुलबिन्दुरूपम् अवधीर्यतम् इतः प्राप्य पूर्वं नास्ति इति वाग्भवोपलक्षिताया अस्याः विमर्शशक्त्या इत्यर्थः। ब्रह्मग्रन्थिः तस्य परब्रह्मतनोः शिवस्य ग्रन्थिरूपं तत्परबिन्दुं गोलकाकारं। ब्रह्मग्रन्थिः मतान्तरे मूलाधारे एव भवति किन्तु अत्र शिवस्य ग्रन्थिरूपं तत्परबिन्दु अर्थात परबिन्दुः ब्रह्मग्रन्थि विष्णु रुद्रग्रन्थि तत्र तृतीया ग्रन्थि परबिन्दुरूप
गोलकाकारं विनिर्भृत्यत समरसी भावेन तादात्म्यं प्राप्यते। तत्र प्राप्य तस्मात् ऊर्ध्वगमावधे शिवस्थानाद् आजगम आज्ञाम् आगत्य, शिवस्थानात् ब्रह्मरन्ध्रात् आज्ञाचक्रम् आगत्य तत्र भगवत्याः ध्यानं कुर्यात्। यद्वा जिह्वाग्रे ततः आज्ञाचक्रात् तालुमूले, तालुमूले किं भवति, तालुमूले तालुमूले तालुमूलात् ब्रह्मरन्ध्रं, ब्रह्मरन्ध्रात् भवति इन्द्रयोनि इत्यस्मात् लम्बिका, लम्बिकातः तालुमूले, तालुमूलात् जिह्वाग्रे, विश्रान्तिः जिह्वाग्रे भवति। एवं वाग्भीषस्य साधनप्रकारः ब्रह्मरन्ध्रम् इति पाठे सुगमम् एव। अत्र टिप्पण्यां लिख्यते षोडशकलापूर्णेन्दु मण्डलान्तम् उल्लासस्य कुलशृङ्गाटक विष्ट उपदिष्ट ब्रह्मग्रन्थिसंज्ञकम्। ब्रह्मग्रन्थि मूलाधारे भवति परामृततेजः समृद्धकं कदम्बगोलकाकारं परबिन्दुं विगाह्य प्रविश्य ततक्षीरधारावद् अमृतधारामूर्त्या स्रवन्त्यां तदनुक्रांत सप्तषष्टिवर्णक्रमा अनादि क्रमम् क्रमनादिन्या परिप्लुत सकुलधारया सकलकुलधारया लम्बिकारन्ध्रेण तालुमूलम् अवगाह्य जिह्वाम् आपूर्य तदग्रे बिन्दुभिर्निस्सरन्ति परामृततेजो वाङ्मयी मूढशक्त्या व्यवधानेन यावत् फलोदयं ध्यायेत। फलोदयम् अस्य तु पाण्डित्यादि तत्र सारस्वतप्राप्तिः इति। मालिका विजयमालिनी विजयरूप निरूपित नीत्या परमेश्वरी परावाक् प्रसरन्ति इच्छाज्ञानक्रियाशक्तिरूपताम् आश्रित्वा बीजयोनिवर्गवर्ग्यरूपां शिवशक्तिमाहेश्वर्यादिवाचिकाम् आदिक्षान्तरूपां मात्रात्मकतां श्रित्वा जिह्वाग्रात् निर्गच्छति, जिह्वाग्रात् निर्गच्छन्ति इति भावयेत। तो जिह्वाग्रात् तत्र लम्बिकाग्रात् तालुमूले, तालुमूलात् जिह्वायां, जिह्वातः जिह्वाग्रे, जिह्वाग्रात् तत्र निर्गच्छति। यद्वा जिह्वाग्रे ज्योतिरूपां ध्यायेत चिन्तयेत् इति भावः। तत्र चिन्तनं पुनर्निभालनं नष्टहृदय एवं ध्यायमानः तस्य नष्टहृदयः ग्राम्यः मूर्खः अतिपातकी। नष्टहृदयः नाम यस्य हृदयं नष्टं, यस्य हृदये किमपि एतत् चैतन्यं नावशिष्टं, अतीव जडत्वात् ग्राम्यः भवति। ये श्लीलादौ यः निरतः तावदैक प्रसक्तः, मूर्खः यः धीरधारणावती मेधा यद्वा श्रवण ऊह और तर्क इत्यादिषु असमर्थः, तत्र मूर्खः अतिपातकी। ये पातकी महापातक उपपातकेषु उपपातकेभ्यः यः जडतामापन्नः षठोऽपि दुष्टः अपि यः पादमेकं सुस्पष्टं वक्तुमक्षमः, यः एकपादमात्रमपि स्पष्टतया शुद्धं वक्तुम् उच्चारयितुं न जानाति, तादृशः जडः मूकः अतिदुर्मेधा। दुर्मेधा भवति, धीरधारणावती मेधा भवति, यः किमुच्यते इति अधिगन्तुं न शक्नोति। यदि कथा यथा कथञ्चित् अधिगन्तुं शक्नुयात् तर्हि अपि तं दीर्घं यावत् धारणे असमर्थः स भवति दुर्मेधा। गतप्रज्ञः अनवधानात् यस्य प्रज्ञा विनष्टधीः बुद्धिभ्रष्टः, यस्य बुद्धिः सर्वथा भ्रष्टः, तादृशः सन्नपि य अस्य वाग्भवकूटस्य उपासनया वाग्मी वाचस्पतिरिवापरः जायते। सत्पंडित घटाटोप तेजा अप्रतिहत प्रभः। सत्पंडितानां घटाः समूहस्य यः आटोपः तत्र अपतेजा अप्रतिहत प्रभः, तत्रापि तस्य प्रतिभायाः हननं, तस्य प्रभा न नश्यति। अर्थात् तादृशः वाग्भवकूटस्य उपासकः एवं विधः सन्नपि
अत्र ग्राम्यः पशुकर्मरताः मूर्खाः सदसद्विवेकानभिज्ञाः आदिपादिकी निषिद्धसेवी शठः वञ्चकः जडः अनवहितः मूकः अस्फुरितवाक् अतिमेत् दुर्मेधा अतिशयेन दुर्बुद्धि गतप्रज्ञो गतस्थिरप्रज्ञानः विनष्टधि अनुपन्नधि इति अर्थ इति ऋजुविमर्शिनीकारः। पंडिताः पंडा सम्यक् दर्शनी प्रज्ञा पंडानां भवति सम्यक् तदात्मानात्मविवेचनी बुद्धिः भवति पंडा तत्र प्रज्ञा यस्य उत्पन्ना ते पंडिता घटा समूह आटोपो गरवः। तो ईदृशानां पंडितानां आटोपेऽपि यः अप्रतिहत प्रवाह प्रारंभ मध्य विश्रांति दशासु अस्खलित वक्त्रतेजा तस्य वाचां मथात् तस्य तेजः न नश्यति। तत्र तेजः भवति उपनिषत्सु वाक्यानि सन्ति मुखान् नीलं न वैति चक्रुः नैनं कृताक्यते तपतः इत्यादिवत् तत्र अप्रतिहत प्रभाः स भवति। अत्राभियुक्तवचनम् इत निगदितवानसौ महात्मा परिकरबन्धगृहीत वक्त्रतेजा अकथयदिदमयज्ञतोपशान्त्यै परमपदैकविबोधकं वसिष्ठः। अकथयदिदम् अज्ञतोपशान्त्यै परमपदैकविबोधकं वसिष्ठः एवम् इति निगदितवान् परिकरबन्धगृहीतवक्त्रतेजाः इति योगवासिष्ठस्य भक्तुः वसिष्ठस्य अत्र महात्म्यम् अस्मिन् श्लोके वर्तते। यद् कथ्यते हि हृदयगमयोपमान युक्त्या गिरा मधुरमुग्धपदार्थया च श्रोतुस्तदङ्ग हृदयं परितो विसारी व्याप्नोति तैलमिव वारिणि वार्यशङ्काम्। यत्किमपि ईदृशेभ्यः वसिष्ठेन यत् कथ्यते हृदयं गमया उपमानयुक्त उपमानादिभिः युक्त्यादिभिः यत्किमपि अद्वैतसिद्धान्तं भगवतः रामस्य तदभङ्ग्या सर्वेषामपि श्रोतॄणां कृते यत् कथ्यते मधुरमुग्धपदार्थया गिरया यदुच्यते श्रोतुस्तदङ्ग हृदयं परितो व्यसारी। श्रोतो अंग परितो व्यसारी व्याप्नोति तैलमेव वारिणि वार्य शंकां निवार्य तैलं यथा वारिणि जले जलं व्याप्नोति तद्वदेव हृदयं परितो विसारी श्रोतोः तदंगम हृदयं व्याप्नोति। अर्थात हृदयंगामिन्या गिरया भगवान् वसिष्ठः सर्वान् प्रबोधितवान् इति अस्य योगवासिष्ठस्य किम् अभिप्रायः। सतर्केऽपि सत्तर्कः न तु सतर्कः सत्तर्कः सतां तर्कः उपनिषत् सत्तर्कः भवति उपनिषदोक्तः उपनिषद्रीत्या तर्कः ऊह आगमयुक्त्यनुभवोपेतः सत्तर्कः सारशब्दः उत्कर्षः सत्तर्कसारः। अस्य वाग्भवकूटस्य उपासकस्य फलं वाग्भवकूटस्य उपास्ति फलम् अत्र उच्यते। सत्तर्क पदवाक्यार्थ शब्दालंकार सारवित जायते। सत्तर्कः श्रुतियुक्त श्रुति अनुकूल तर्कवान तर्केषु निष्णातः भवति। पदवाक्य प्रमाण पदे वाक्ये अर्थे शब्दे अलंकारे तस्य सुष्ठुगतिः जायते अर्थात येषां सारं जानाति। वातोद्भूत समुद्रिमाला समुद्रोर्मिमाला तुल्यैः उपन्यसेत। यथा वाते वायुवेगेन समुद्रस्य ऊर्मि अर्थात लहरीणां माला यथा भवति तथैव सहज अर्थात विनैव आयासं विना एव तस्य कृते सर्वाणि पदवाक्य शब्द अर्थ अलंकार इत्यादीनां तस्य कृते सर्वं स्फुरति। अच्छा आगम युक्त अनुभवोपेतः सत्तर्कः आगम युक्ति अनुभवः आगम शास्त्र स्वानुभवः और युक्ति तर्केण सार शब्दः उत्कर्षवाची। सुकुमारतर स्फार रीति अलंकार पूर्वकैः पदगुम्भैर्महाकाव्यकर्ता देवेशि जायते। कः वाग्भवकूटस्य वाग्भव बीजस्य उपासक
वेद वेदांग वेदांत सिद्धांत ज्ञानपारगः ज्योतिषशास्त्री इतिहासादि मीमांसा स्मृतिवाक्य पुराण रसवादादि गारुड़ानेक मंत्रविद पाताल शास्त्र विज्ञान भूत तंत्रार्थ तत्वविद विचित्र कर्म कर्मादि शिल्पानेक विचक्षण महाव्याकरणोतार शब्द संस्कृत सर्वगीहि सर्वभाषार्थज्ञानी समस्त लिपिकर्मविद समस्त लिपिकर्मविद नाना शास्त्रार्थ दीक्षा आदिवेत्ता नाना शास्त्रार्थ शीक्षादिवेत्ता भुवन विश्रुतः सर्वांगमयवेत्ता च सर्वज्ञो देवी जायते। तो एतावता अस्य वाग्भव बीजस्य वाग्भवस्य उपासकस्य फलं प्रोक्तम्। इदानीम् एकैकस्य ये अर्थः अनेनापि अर्थरत्नावलीकारेण अपि अतीव सुष्ठुतरं प्रतिपादितम्। सत्तर्कः स्वयं अप्रतिहत प्रभावः पंडितानां पुरतः विदुषां पुरतः सर्वेपि हतप्रज्ञाः किं हतप्रभाः भवन्ति, किन्तु सन्नेव तस्याटोपस्य जेता भवति। पंडितान् सत्पंडितान् अष्टादश विद्यास्थानेषु कृतभूरि परिश्रमाणां संसदि अपि तस्य वाग्भवकूटस्य उपासकस्य पराभवः न भवति। सत्तर्क पदवाक्यार्थ शब्दालंकारस्य सारं जानाति। अत्र विनष्टधि अधिगम्य मानार्थावधारणा समरति। अभिगम्यमान अर्थावधारणा समरति। यत्किमपि वचोभिः यद् उच्चार्यते प्रतिपाद्यते तस्य अर्थम् अधिगन्तुम् असमर्थः भवति विनष्टधिः। पंडितानां घटाः समूहः आटोपः अवलेपः अवलेपः गर्वः दर्पः अप्रतिप्रभः अव्याहतप्रभावः स भवति कः वाग्भवकूटस्य उपासकः। सत्तर्क इति सत्शब्दप्रतिपदमलङ्कारपदान्तमनुबध्नाति। सत्शब्दः प्रतिपदम् अलङ्कारपदान्तम् अनुबध्नाति। तर्कः ऊह उत्प्रेक्षा इति यावत्। सताम् ऊह इति वा अस्य अर्थः भवितुं शक्नोति। अन्यथा वेदांतेषु सत्तर्क नाम उपनिषत् श्रुति अनुकूल तर्क। वाक्यं शब्द प्रतिपाद्य अर्था जाति रूप उपमानादयो अलङ्काराः तेषां हृदयं सारं वेत्ति इति सारवित्। तर्काः पदार्थ पदगुम्फैः पदसमूहैः। वेदः कर्मकाण्ड वेद इति पदेन प्रायशः कर्मकाण्डस्य ग्रहणं भवति। कर्मकाण्डं पूर्वमीमांसायाः वेदांगं निरुक्तादि वेदांत अध्यात्मभागः सिद्धान्तः शैवशास्त्रं। ज्ञानशब्दो वेदादि चतुर्षु संबध्यते। वेदः विसिद्धान्तं यदि अन्योन्य समर्पकत्वं स्वातन्त्र्येण न कस्यापि समर्पकत्वम् अतएव ज्ञान इति पदेन वेदे वेदांगे वेदान्ते सिद्धान्ते रूढिः वर्तते। पारगः परां काष्ठां प्राप्तः। ज्योतिषशास्त्रम् आर्यभटीयादि ज्योतिषशास्त्रम् आर्यभटी और किं भवति पाराशरी इत्यादीनाम् इत्यादिषु अपि पारंगतः जायते। इतिहासादि भारतादि मीमांसा पूर्वमीमांसा मीमांसा द्वयोः पंडितः भवति। स्मृतिः मनवादिशास्त्रं वाक्यानि गोष्ठीषु विदग्धैः प्रयुक्तानि पंचा अवयव वाक्यानि। पंचावयव वाक्यानि हेतु उदाहरण प्रतिज्ञा हेतु उदाहरण आक्षेपः उपनय निगमन उपनय निगमन एवं पंचा अवयव युक्तानि विदितः सर्वत्र। सर्वत्र तस्य अबाधिता घटिर्भवति। तत्र एतेषु सर्वत्र विद्यासु वाक्येषु च कातुतन्या चण्ड्यां वर्तते। आद्येषु वाक्येषु च कातुतन्या। विवेकदीपेषु आद्येषु वाक्येषु च कातुतन्या। ममत्वगर्तेति अन्यत्रापि वर्तते। मेधासि देवी विदिता अखिल शास्त्रसारा दुर्गासि दुर्ग भवसागर नवरतंगा। मेधासि देवी विदिता अखिल शास्त्रसार। मेधा नाम ये समष्टि मेधा भवति हिरण्यगर्भः महत्तत्वं महत्तत्वरूपिणी भवति
अखिलशास्त्राणां सर्वेषामेव शास्त्राणां सारं तस्यां निगृहीतं वर्तते भगवत्यां। तो तस्यैव वाग्भवकूटस्य उपासकः तया एव भगवत्या उपकृतः अनुग्रहीतः ईदृशः विद्वान् भवति। पुराणम् अष्टादशसङ्ख्या रसवाक्तन्त्रं चण्डकाकी काकचण्डेश्वरी मतम् और आदि शब्दों गंधयुक्त्यादि तंत्रम परामर्शति। पाताल शास्त्रम विरद्वार प्रकाशकम शास्त्रम। पाताल फीले धनादीनि यत्र निखन्यन्ते तस्य अंजनादिलेपेन क्व वर्तते इत्यादि ज्ञानम् अपि अनेन वाग्भवकूटस्य उपासकस्य सुलभं भवति। विचित्र आदिपतेन मयमतादिकं दक्षते। विचित्र तत्र प्राकृतापभ्रंश म्लेच्छित प्राकृतादि भाषायां काव्यप्रबन्धादि तत्र तस्य काव्यप्रबन्धादि प्रतिभा तस्य जायते। शिल्पानेक विचक्षण गिरिस्तंभ उदधि पान असुरभक्षण इंद्रपद भ्रंशादि प्रवीणः सतु जायते। उपासकः महाव्याकरणे इत्यत्र महत्शब्देन महर्षि प्रणीतं महाभाष्यादिकं लक्ष्यते। महाव्याकरणस्यापि वाग्भवकूटस्य उपासकः ज्ञाता भवति। सर्वभाषार्थज्ञानी सर्वेषां जन्तूनां तत्र योगशास्त्रे लिखितं सर्वभूतऋतज्ञानं भवति। शब्दार्थयोः प्रत्ययसंयमात् सर्वभूतऋतज्ञानं भवति। सर्वेषां जन्तूनां ये पशुपक्षीणाम् अपि भाषायाः ऋतस्य ज्ञानं तेन स जानाति। यथा योग्यं मनुष्याणां भाषां विजानाति पक्षादीनां विरुतं च जानाति। यदाह पक्षवाक्यश्रवणप्रतिक्रिययोः कण्वं प्रतिव्यासमुनिः विश्वामित्रसुतां ब्रह्मन्यासभूतां भरस्व वै कामक्रोधौ अजितवान् सखा ते कौशिकीं गताः तस्मात् पोषय तत्पुत्रीं दयावानिति ते ब्रुवन् सर्वभूतऋतज्ञोऽहं दयावान् सर्वजन्तुषु। विश्वामित्रस्य सुतां ये ज्ञापयन् तत्र महाभारते लिखितं सर्वभूतऋतज्ञोऽहं दयावान् सर्वजन्तुषु निर्जनेऽपि महारण्ये शकुन्तैः पक्षिभिः परिवारिताम् आनयित्वा ततश्चैनां दुहितृत्वे नियोजयम्। दुहितृत्वे अर्थात् तस्य कस्य विश्वामित्रस्य सुतां न्यासभूताम् अनेन पालिता कौशिकेन। गौतमेन हुआ कण्वः पालितवान्। कलवेन तो तद्भवति सर्वभूतऋतज्ञानम्। नानाशास्त्रार्थ शिक्षादिवेत्ता भुवन विश्रुताः अनेक शास्त्राणां शिक्षाणां वेत्ता भवति। भुवने तस्य लोके कीर्तिः अपि भवति। एकस्तु कस्य जानाति किन्तु तं कोऽपि न जानाति। अन्ये एवं जानानः अपि सर्वेभ्यः लोकेषु विश्रुताः लब्धख्यातयः भवन्ति। सर्ववाङ्मयवेत्ता च सर्वज्ञो देवि जायते। तथा कामकलारूपा मदनाङ्कुरगोचरे उदयार्यमबिम्बाभा समुज्ज्वल वपुप्रिये। एवं समस्त लिपिकर्म बहु भेद भिन्नाक्षर षोडश लिपि अक्षराणां ज्ञाता भवति। षोडश लिप्यक्षराणि सन्ति। मयि गणपतिसहस्रस्तोत्रे सहस्रनामसु षोडश लिपयः सन्ति। तासां सर्वासामपि लिपीनां ज्ञाता भवति। नानाशास्त्रं न्यायवैशेषिक सांख्ययोग बौद्धार्थ पाशुप पांचरात्र भरतवात्स्यायनी इत्यादि शास्त्राणां शिक्षा शिक्षते अनया इति शिक्षा वर्णाद्युच्चार लक्षणम्। शिक्ष्यन्त इति वा शिक्षा वर्णादयः तत्र अडागमः दैर्घ्यं तत्र भवति। शिक्षा इति छान्दसा इति मन्यते। अडागमः छान्दसा। शिक्षां व्याख्यास्यामः इत्यत्र शिक्ष्यते अनया इति वर्णाद्युच्चारण लक्षणम्। शिक्ष्यन्त इति वा शिक्षा वर्णादयः शिक्षैव शिक्षा दैर्घ्यम् आगम आयातम्। भुवन विश्रुतो लोकेषु प्रत्यतयत्। शिक्षा शिक्ष्यते अनया इति वर्णाद्युच्चारण लक्षणं शिक्षा। सर्वज्ञो देवि जायत इति ईश्वरकल्पो भवति। तत्र निदिशे सर्वज्ञबीजं योगशास्त्रे लिखितं। स एव ईश्वरः तस्य विमर्शशक्तिः वा यस्य हृदये स्थिताः
तस्य सर्वज्ञत्वे कियत् शंका। अथ सर्वकामराजबीज साधनं माह इति यावत् वाग्भवबीजस्य साधनम् उक्तम्। तवापर्णे कर्णे विशति मनुवर्णे फलमिदम्। किं लिखितं तत्र दिव्यपराधं क्षमापणे त्वया स्मर्यते बॉबी भट्टजी। जी स्वामीचंद अथवा पढ़ने का स्वपाको जलपाको भवति मधुपाकोपमगिरा निरातंको रंगो विहरति चिरंकोटिकनपे। तवापर्णे कर्णे विशति मनुवर्णे फलमिदम् जनः को जानीते जननीयं च विधौ। तो यदि केवलं कर्णकुहरे एकं वर्णाक्षरम् अपि भगवत्याः बीजमन्त्रस्य प्रविशति तस्य एवं विधः फलं भवति। यदि विधिपूर्वकं दीक्षापूर्वकं मन्त्रस्य दीक्षां गृहीत्वा और विधिपूर्वकम् अनुष्ठानं कृतं तस्य फलं कः जानाति। जननीयं जपविधौ। विधिपूर्वकं जपेन यत् फलं भवति तद् कः कल्पयितुम् अपि शक्नोति। तो एतावता वाग्भवकूटस्य किं प्रोक्तं सर्वज्ञत्व इति फलं प्रोक्तम्। अथ कामराजबीज साधनं माह। द्वितीय बीजं भवति कामराज ककार लकार ईमकारः। तथा यथा वाग्भवबीज साधनम् उक्तं कामकला कामबीज सारभूता शक्तिरिति शेषः। स्फुरद्दीपशिखाकारा बिंदुधारा प्रवर्षिणी समस्त भुवना भोग कवली कृतजीविता महास्वमहिमा क्रांत स्वस्थाहंकृति भूमिका क्रमेण च ततो नंग पर्यंतम प्लोलसंत्यपि शरीरानंग पर्यंतम एकैवा सुभयात्मिका एकैक वा सु उभय वा उभयात्मिका ततो भवति देवेशी सर्वशृंगारमानिनां रागिणां साधको देवी बाधको मदनाधिकः। तद्दृष्टिपथगा नारी सुरी वा यदि वा सुरी विद्याधरी किन्नरी वा यक्षनागांगनाथवा प्रचंडधर भूपाल कन्यका सिद्ध कन्यका। तो आदौ अस्य कामराजबीजस्य कामकलायाः स्वरूपं निरूप्य तथा कामकलारूपा मदनांकुर गोचरी। मदनांकुरः भवति इच्छाशक्ति। इच्छाशक्तिः या तथा यथा वाग्भवबीज साधनम् उक्तं तथैव कामकलारूपा कामराजबीज सारभूता शक्तिरिति शेषः। अस्य अर्थरत्नावलीकारे तथा कामरूप इत्यारभ्य एकैवम् अभयात्मिका इत्यन्तेन श्लोकसमुदायेन कामराजबीज साधन प्रकारम् उपदिशति। तथा कामकलारूपा मदनांकुरगोचर इत्यस्य तथा पूर्वं वाग्भवबीज साधनावसरे बीजात् वाग्भवबीजात्मना शक्तिं चिन्तयेत् इति उक्तम्। तो अत्र यथा पूर्वं वाग्भवबीज साधनावसरे वाग्भवबीजात्मना शक्तिं चिन्तयेत् अर्थात् वाग्भवबीजस्य एव सदृशं तस्य आत्मरूपेण आत्मरूपा शक्तिः भवति कामकला। तथा तेनैव प्रकारेण अनन्तरं तथा कामकला इत्यादि ग्रंथेन कामकलादि बीज साधनं निगत्यते अग्रे वक्ष्यमाणग्रन्थेन तथा प्राग्वद्वाग्भववद् इत्यर्थः। यथा पुरा वाग्भवकूटस्य माहात्म्यम् अनुष्ठान प्रकारं तत्र अनुष्ठातुः वेश आवरण इत्यादिकं कीदृशं स्यात् और देव्याः सर्वशुक्लायाः सरस्वत्याः पूजा उपस्करणानि पूजायां यत्किमपि पत्र गंध अक्षत पुष्प धूपदीपादीनां कीदृशानि सन्ति धूपदीपादीनि तत्सर्वं निरूप्य इदानीं कामकलायाः ध्यानं भवति। अतः यद्वा मध्यमपदलोपी समासः शाकपार्थिवादिवत् कोणे नित्यम् अविनाभावेन सन्निहितत्वात्। तत्र कामकला इत्यत्र कामबीजस्य कला तद्भवति कामकला। तो मध्यपदलोपी समासः कामकला तरुणारुणतरणिबिम्ब प्रभा अस्य रूपं भवति तरुण अरुणबिम्ब सद्यः उदीयमान सूर्यस्य शुकतुण्डसदृशः यादृशी छविर्भवति तादृशी छविः भवति भगवत्याः कामकला।
स्फुरद्दीपशिखाकारा मूलबिन्दोः कुलबिन्दुपर्यन्तं दीर्घीभवन् निर्मलप्रदीपप्रभाकारा मूलशक्तिः प्रातस्तरुणसूर्यवद् अतिरक्ताः दीपशिखावद् ऊर्ध्वदीप्तिमतां वक्ति इति अविरोधः बिन्दुधारा प्रवर्षिणी सूक्ष्मतर शक्ति शिखा उष्ण मृणालनादान्तः प्रस्फुरद् योनिवलय मदना योनिर अत्र भवति त्रिकोणं योनिवलय मदनाङ्कुरस्थाने शक्तिर्महाकामकलारूपतया महाकामबीजात्मना चिन्तनीया इत्यर्थः वाग्भवबीजस्य अन्ते अग्रे भवति शक्तिः एवं रूपः तरुणारुणबिम्बाभा समुज्ज्वलद् वपुः इति आदित्यमण्डलप्रभा मोषितकिरणसंहतिः तत्र ये अलङ्कारः वर्तते यया स्वकिरणसंहतिभिः उद्यत अर्थात् उद्यत सूर्यस्य मण्डलस्य या रक्तिम छटा प्रभा भवति सा मुष्णीयते अर्थात् अवरीक्रियते तादृशं कामबीजं ध्यायेत् कोरतः अतिरिक्ता चिन्तनीया इति यावत् ततोपि अतिरिक्तम् अरुणवर्णं चिन्तयेत् स्फुरद्दीपशिखाकार तत्र एतावता तु केवलम् अस्य प्रभायाः एव तावत् निरूपणम् आसीत् स्वरूपस्य निरूपणं भवति स्फुरद्दीपशिखाकार दीपशिखावत् तस्याः कामकलायाः ध्यानं भवति मूलाधारादु उपरि पर्यस्ता स्वाधिष्ठानादारभ्य ब्रह्मरन्ध्रपर्यन्तं कामकलायाः ध्यानं भवति प्रस्फुरद् सहस्रकमलकर्णिका पर्यन्तम् दीपशिखाकारा दीपप्रभावत् दीपस्य यादृशी प्रभावति तद्वत् चिन्तनीया मूलशक्तिः इति तरुणारुणबिम्बावः चिन्तनीय इत्युक्त्वा तदनन्तरम् एव दीपकलावष्टब्धम् इत्यर्थः दीपकलया अवष्टब्धं तत्र स्थिरीभूतम् अस्य अयम् अर्थः दीपकला अवष्टब्धः महता स्वमहिमना आक्रान्तं सर्वं तया आक्रान्तहेतुना स्वस्था सुखेन स्थिता सर्वप्राणिनाम् अहङ्कृति भूमिका अवस्थितिः एतत्पर्यन्तं कामकलायाः विशेषणम् आदौ कामकलायाः प्रभा छटा कीदृशी वर्तते वर्णम् उद्यत आदित्यसङ्काशः तदनन्तरम् अत्र कामकलायाः विशेषणम् अहङ्कारभूमिका और मध्ये उद्यद्दीपशिखाकारा तद्भवति रूपम् प्रोलसन्तीं मूलाद अकुलशिवावधितस्थानं निर्भिद्य प्रकर्षेण ऊर्ध्वं स्फुरति इत्यर्थः अपि पुनरर्धे शरीर इति शरीरानङ्गपर्यन्तम् अनङ्गपर्यन्तं द्वादशान्तम् पुनः प्रतिलोममार्गेण सृष्टिक्रमेण योनिस्थानगता अनङ्गशब्दवाच्य वाची पुरुषपर्यन्तम् इत्यर्थः एकैवम् उभयात्मिका एका एव कामकला मध्यबीजाधिष्ठानभूता सृष्टिसंहारात्मना गमागमम् अनुभवन्ती उभयात्मिका परमशक्तिरिति यावत् लघुवाचार्यस्य मते कामकला एव कुण्डलिनी शक्तिः कुण्डलिनी इति विश्वजनन व्यापारबद्धोद्यम ज्ञात्वेत्थं न पुनः स्पृशन्ति जननी गर्भैर्भगत्वं नराः सृष्टिसंहारात्मना गमागमम् अनुभवन्ती उभयात्मिका परमशक्तिः भवति कामकला तस्याः स्थानं तस्य रूपं तस्य आभा और तस्य स्थानं शरीरे स्थानं कुत्र भवति इति निरूप्य इदानीं महास्वमहिमाक्रान्त स्वस्थाहङ्कृति भूमिका क्रमेण च ततोऽनङ्ग पर्यन्तं प्रोलस स्वस्थ अहङ्कृति भूमिका स्वविश्रान्तेः अनन्तरं यः पूर्णाहन्तायाः स्फारः भवति तस्य नाम स्वस्थ स्वस्मिन् स्थित्वा या अहङ्कृतिः सा यस्य भूमिका ततो अनङ्गपर्यन्तं प्रोलसन्त्यपि अनङ्ग अत्र शिवपर्यायत्वेन स्वीकृतम् अनङ्गपर्यन्तम् अकुलस्थ अनङ्गाविधेय परमशिवावधिः अच्छा जी क्रमेण तु ततोऽनङ्गपर्यन्तं प्रोलसन्ति उपान्तस्य महिमाक्रान्तध्वस्ताहङ्कृति भूमिका अत्र महिमया आक्रान्त अहङ्कृति भूमिका ध्वस्ता येन इत्यप्यस्य
पदच्छेदः भवति। महास्वमहिमाक्रान्त स्वमहिमना ये यया सर्वात्मेश्वर परमसावरस्यात्मक परानंद अनुभव लक्षणापहारं भाव संव्याप्ति विनाशित इदं भावः अहंकृति भूमिका मायाधस्तनीय शून्य प्रमात्रत्वं येन नाशितम् अनंग पर्यंतम परमशिव बिंदु पर्यंतम एवं अनवरतम प्रोलसंत्यपि शरीरानंग पर्यंतम एकैकम उभयात्मिका कुलबिंदुर अकुल पर्यंतम अकुल बिंदोः कुल पर्यंतम अकुलात् कुलं कुलात् अकुलं पर्यंतम गमागमः भवति। तदनन्तरं क्रमेण मूलाधारादि आरोहावरोह क्रमेण ब्रह्मरंध्रं नीत्वा सहस्रार कमलकर्णिकां तस्फुरिताधोमुखे परमशिवा पर्यंतम वधशक्तिम् उल्लासन्ति महाकामराज बीज रूपा ध्यातव्या एवं अस्य ध्यानं क्रियते। अस्य प्रभा कीदृशी छटा भवति आभा भवति कीदृशं रूपं भवति उद्यत दीपशिखाकार तदनन्तरं कीदृशं रूपं भवति और क्वा अस्य स्थानं शरीरे क्वा ध्यानं भवति आरोहावरोह क्रमेण इति एतावता निरूपितम्। शरीरानंग पर्यंतम वित्यस्य तस्माद् अनंग शिवस्थान ब्रह्मरंध्रादारभ्य मूलाधार भूमिका अवरोह क्रमेण शरीरानंग पर्यंतम कुल संबंधी बिंदु रूपा अनंगाख्य मूलाधार वलयित वलय निलय पर्यंतम पूर्ववध्यायेत। एवं उपरि गत्वा कुलात् अकुलं अकुलात् कुलम् एवं आगच्छन्ति मूले शृंगाटकस्य मध्ये कर्णिकायां यथावत् यदा पूर्वं ध्यातं तथैव ध्यायेत। एवं उभयात्मिका सूक्ष्म तंतु रूपिणी चितशक्ति रेखा एवं उभयात्मना अग्निशोमात्मना द्राव्यद्रावक भेदेन चिंतनीया इति भावः। अथ शक्तिरज्ञात्मिका ऊर्ध्वशक्तिः सोमात्मिका इति यावत्। तत्र अन्यत्र शास्त्रेषु त्रिकागमेषु अधशक्ति अध कुंडलिनी अग्नियात्मिका भवति ऊर्ध्वकुंडलिनी सोमात्मिका मध्यकुंडलिनी सूर्यात्मिका ततो देवी देवेशि भवति देवेशि इत्यादि आरभ्य वशगा देवी जायन्त इति श्लोक समुदाये कामराज बीजस्य साधन फलम। तो अत्र एवं मोहनीयम ससद्यः संक्षोभम नयति वनिता इत्यति लघु त्रिलोकीमप्याशु भ्रमयसि भ्रमयति रवीन्दुस्तनयुग। तो सद्यः वनिता संक्षोभम करोति इत्यस्य फल्गुफलम् इति अति लघु त्रिलोकीमप्याशु भ्रमयति रवीन्दुस्तन। स तु इच्छा स्वेच्छाया प्रथमा त्रुटिः तो ज्ञानेच्छा क्रिया प्राथमिका या सशिक्षोन्मेषा हेतुभूता या इच्छा आसीत् सा एव कामकलारूपेण जनानां हृदये निवसति। ये कामकलायाः पूजना उपासनादिकं कुर्वन्ति यद्वा गुरोः मुखात् अधिगतेन उपायेन कामकलायाः ऐकलौल्यं स्वहृदये भावयन्ति। द्रुतपाठादिविधौ दरदर्शनादिविधौ चर्मधातु विसर्गादिविधौ अत्र अवधानपूर्वकं ये कामकलायाः ध्यानं कुर्वन्ति तेषां तत् हृदये तस्याः एव आविर्भावः भवति। और ये अन्यत्र योषित वशीकार इत्यादि फलं तु कामकलायाः अति लघु। मुख्यं फलं गर्भैरवगत्वं नरः शक्तिः कुण्डलिनीति विश्वजनन व्यापारबद्धोद्यमा ज्ञात्वेत्थं न पुनः स्पृशन्ति जननी गर्भैर्भकत्वं नराः पुनः तस्य जन्म न भवति इत्येव अस्य महत्फलं। को वा न जातो हि को यस्य पुनर्न जन्म मृतो हि को यस्य पुनर्न मृत्यु यस्य जन्म मृत्यु परंपरायाः उच्छेदः जातः तेनैव परमं फलं प्राप्तम् इत्येव कामकलायाः इच्छा भगवतः परमेश्वरस्य इच्छाशक्तिरूपिण्याः कामकलायाः साफल्यम् उपासनायाः अवान्तरफलं स्वः अध्येष्यामः। ओम नमोऽहं पदार्थाय लोकानां सिद्धिहेतवे सच्चिदानन्दरूपाय शिवाय परमात्मने। ओम नमः शिवाय सततं पंचकृत्यविदायिने चिदानन्दघनस्वात्मा परमार्थावभास नारायण। Complemente संपदा सब टाइम से निकल ले। जी।